श्री गुरुभ्यो नमः हरि ओम। श्रीमद् भागवतम कैंटो 10 द समम बोनम चैप्टर 69 नारद मुनि विजिट्स लॉर्ड कृष्णास पैलेसेस इन द्वारका। श्रीशुक उवाच नरकं निहतं श्रुत्वा ततोद्वाहं च योषितां कृष्णेनैकेन बह्वीनां तद्दिदृक्षुस्म नारदः छित्रं बतैतद्येकेन वपुषा युगपत्पृथक् गृहेषु द्वष्टसाहस्रम् स्त्रियैकमुदापहत् इत्युत्सुको द्वारपतीं देवर्षिर्द्रष्टुमागमत् पुष्पितोपवनाराम द्विजालीकुलनादिताम् उत्फुल्लेन्धीवराम्बोज कह्लारकुमुदोत्पलैः छुरितेषु सरत्सूच्चैः कूजितां हंससारसैः प्रासादलक्षैर्नवभिर्चुष्टां स्फाटिकराजतैः महामरकतप्रज्ञैः स्वर्णरत्नपरिच्छदैः विभक्तरत्यापतचत्वरापणैः शालासबाबीरुचिरां सुरालयैः संसिक्तमार्गान्गनवीतिदेहलीं पतत्पताकध्वजभारितातपां तस्याम् अन्तपुरं श्रीमद् अर्चितं सर्वदृष्ण्यपैः हरेस्वकौशलं यत्र त्वष्ट्राकार्त्स्न्येन दर्शितं तत्र षोडशभिः सद्म सहस्रैः समलङ्कृतं विवेशैकतमं शौरेः पत्नीनां भवनं महत् विष्ठब्दं विद्रुमस्तम्भैर्वैदुर्यफलकोत्तमैः इन्द्रनीलमयैकुट्यैर्जगत्या चाहतद्विषा वितानैर्निर्मितैस्त्वष्ट्रा मुक्तादामविलम्बिभिः दान्तैरासनपर्यङ्कैर् मण्युत्तमपरिष्कृतैः दासीभिर्निष्ककण्ठीभिः सुवासोभिरलङ्कृतं भुम्भिः सकञ्चुकोष्णीष सुवस्त्रमणिकुण्डलैः रत्नप्रदीपनिकरद्युतिभिर्निरस्त वान्तं विचित्रबलपीषु शिखण्डिनोऽङ्ग नृत्यन्ति यत्र विहिता गुरुदूपमक्षैर्निर्यान्तमिक्ष्यगणबुद्धय उन्नदन्तः तस्मिन् समानगुणरूपभयः सुवेश दासी सहस्रयुतयानुसपं गृहिण्या विप्रददर्श चमरव्यजनेन रुक्म दण्डेन सत्पतिं परिवीजयन्त्या तं सन्निरीक्ष्य भगवान् सहसोत्थितश्री भर्यन् कतः सकलधर्मभृतां वरिष्ठः आनम्य पादयुगलं शिरसा किरीट
पुष्टेन सांजलरभी विशदासने स्वे तस्या वनिज्य चरणौ तदपस्व मूर्ध्ना भिभ्रज्जगद्गुरुतमोऽपि सतां पतिर्हि ब्रह्मण्यदेव इति यद्गुणनाम युक्तम् तस्यैव यच्छरणशौचमशेषतीर्थम् सम्पूज्य देवऋषिवर्यम् ऋषिपुराणो नारायणो नरसको विदिनोदितेन वाण्या बिभाष्यमितयामृतमिष्टया तम् प्राह प्रभो भगवते करवामहे किम् श्रीनारद उवाच नैवाद्भुतं त्वयि विभो किल लोकनाते मैत्री जनेषु सकलेषु दमखलानां निःश्रेयसाय हि जगत्स्थितिरक्षणाभ्यां स्वैरावतार उरुगाय विधाम सुष्ठु दृष्टं तवान्ग्रियुगलं जनतापवर्गम् ब्रह्मादिबिर्हृदि विचिन्त्यमगाधबोधैः संसारकूपपतितोत्तरणावलम्बम् ध्यायंश्चराम्यनुगृहाण यथा स्मृति स्यात् ततोऽन्यदाविशद्गेहम् कृष्णपत्न्या स नारदः योगेश्वरेश्वरस्याङ्ग योगमाया विवित्सया दीव्यन्तम् अक्षैस्तत्रापि प्रियया चोद्धवेन च भोजितपरया भक्त्या प्रत्युत्तानासनादिभिः पृष्टश्चा विदुषे वासौ कदा यातो भवान् इति ह्रियते किं नु पूर्णानाम् अपूर्णैरस्मदादिभिः अतापि ब्रूहिणो ब्रह्मन् जन्मै तच्छोभनं कुरु स तु विस्मित उत्ताय तूष्णीम् अन्यत् अगात् गृहम् तत्राप्यचष्ट गोविन्दम् लालयन्तं सुतान् शिशून् ततोऽन्यस्मिन् गृहे पश्यन् मज्जनाय कृतोद्यमम् जुह्वन्तं च वितानाग्नीं यजन्तं पञ्चभिर्मकैः भोजयन्तं द्विजान् क्वापि भुञ्जानम् अवशेषितम् क्वापि संज्ञाम् उपासीनम् जपन्तं ब्रह्मवाग्यतम् एकत्र चासि चर्माभ्यां चरन्तम् असि वर्त्मसु अश्वैर्घजैरतै क्वापि विचरन्तं गदाग्रजम् क्वचिच्छयानं पर्यन्के स्थूयमानं च बन्तिभिः मन्त्रयन्तं च कस्मिंश्चिन् मन्त्रिभिश्चोद्धवादिभिः झलक्रीडारतं क्वापि वारमुख्याबलावृतम् कुत्रचिद्विजमुख्येभ्यो ददतं घास्फलङ्कृताः इतिहासपुराणानि शृण्वन्तं मङ्गलानि च हसन्तं हासकतया कदाचित्प्रियया गृहे क्वापि धर्मं सेवमानम् अर्थकामौ च कुत्रचित् ध्यायन्तम् एकमासीनम् पुरुषं प्रकृते परम् शुश्रूषन्तं गुरून् क्वापि कामैर्भोगैः सपर्यया
घोर्वन्तं विग्रहं कैश्चेत् संधिं चान्यत्र केशवं कुत्रापि सह रामेण चिन्तयन्तं सतां शिवं पुत्राणां दुहित्रूणां च खाले विद्युपयापनम् दारैर्वरैस्तत्सदृशैः कल्पयन्तं विभूतिभिः प्रस्तापनोपनयनैरपत्यानां महोत्सवान् वीक्ष्य योगेश्वरेशस्य येषां लोका विसिस्मिरे यजन्तं सकलान् देवान् क्वापि क्रतुभिरूर्जितैः भूर्तयन्तं क्वचिद्धर्मम् कूर्पाराममटादिभिः क्षरन्तं मृगयां क्वापि हयम् आरुह्य सैन्दवम् घ्नन्तं तत्र पशून् मेद्यान् परीतं यदुपुङ्गवैः अव्यक्तलिङ्गं प्रकृतेष्वन्तःपुरगृहादिषु क्वचिच्छरन्तं योगेशम् तत्तद्बाबुभुत्सया अतो वाच हृषीकेशम् नारद प्रहसन् इव योगमायोदयं वीक्ष्य मानुषीं ईयुषो गतिं पिताम योगमायास्ते दुर्दर्शा अपि मायिनां योगेश्वरात्मन्निर्बाता भवत्पादनिषेवया अनुजानीहि मां देव लोकांस्ते यशसा प्लुतान् पर्यटामि तवोद्गायन् लीलाभुवनपावनीः श्रीभगवानुवाच ब्रह्मन् धर्मस्य वक्ताहम् कर्ता तदनुमोदिता तच्छिक्षयन् लोकमिमम् आस्तितपुत्रमाकिदः श्रीशुक उवाच इत्याचरन्तं सद्धर्मान् पावनान् गृहमेदिनां तमेव सर्वगेहेषु सन्तं एकं ददर्शः कृष्णस्यानन्तवीर्यस्य योगमाया महोदयम् मुहुर्दृष्ट्वा ऋषिरबूद् विस्मितो जातकौतुकः इत्यर्थकामधर्मेषु कृष्णेन श्रद्धितात्मना सम्यक् सभाजितप्रीत तमेवानुस्मरन् ययौ एवं मनुष्यपदवीम् अनुवर्तमानो नारायणो किल बबाय गृहीतशक्तिः रेमेन्गषोडशसहस्रवरान्गनानां सव्रीडसौहृदनिरीक्षणहासजुष्टः यानीह विश्वविलयोद्भववृत्तिहेतुः कर्माण्यनन्यविषयाणि हरीश्चकार यस्त्वन्गगायति शृणोत्यनुमोदते वा भक्तिर्भवेद्भगवति ह्यपवर्गमार्गे हरिः ॐ तत्सत्।